चन्दपरित्तं मे सुतं एकं समयं भगवा सावथियं विहरति जेतवने अनाथ चन्दिमा देवपुत्रो राहुना असुरिन्देन गहीतो अथ खो देवपुत्रो भगवन्तं अनुसरमानो गाथं अभासे नमो ते बुद्ध वीरथु विप्रमुतोऽसि सबधि सम्बाधपटिपन्नोऽस्मि तस्समे शरणं भवाति अथ खो भगवा चन्दिमं देवपूत्रम् आरभराहुं असुरिन्दं गाथाय अज्जभासि तथा गतं अर्हन्तं चन्दिमा शरणं गतो राहु चन्दं पमुचन्सु बुद्धलोकानुकम्पकाति अथ को राहु असुरिन्दो चन्दिमं देवपूतं मुंसित्वातरमानरूपो येन वेपचेति असुरिन्दो तेनुपसं कमी एकमन्तं त्वा एकमन्तं ठितं खोराहुं असुरिन्दं वे पचेति असुरिन्दो गाथाय अजभासि किन्नु सन्तरमानोव राहुचन्दं पमुञ्चसि संवेगरूपो आगम् किन्नु भितोवतिष्ठसि सत्तधामे मे फले मुद्धा जीवन्तो न सुखं लभे बुद्धगाथाभिगीतुं हि नोचे चे मुञ्चेय एतेन सचवजेन सर्वदुःखं विनशतु एतेन सच वझेनं स्वभयो विनशतु एतेन स च अजेन सर्वगो